सर्वारिष्टनिवारणस्तोत्रम्। ॐ गणगणपतये नमः। सर्वविघ्नविनाशनाय सर्वारिष्टनिवारणाय सर्वसौख्यप्रदाय बालानां बुद्धिप्रदाय नानाप्रकारधनवाहनभूमिप्रदाय मनोवाञ्छितफलप्रदाय रक्षां कुरु कुरु स्वाहा। ॐ गुरवे नमः। ॐ श्रीकृष्णाय नमः। ॐ बलभद्राय नमः। ॐ श्रीरामाय नमः। ॐ हनुमते नमः। ॐ शिवाय नमः। ॐ जगन्नाथाय नमः। ॐ बद्रीनारायणाय नमः। ॐ श्रीदुर्गादेव्यै नमः। ॐ सूर्याय नमः। ॐ चन्द्राय नमः। ॐ भौमाय नमः। ॐ बुधाय नमः। ॐ गुरवे नमः। ॐ भृगवे नमः। ॐ शनीश्वराय नमः। ॐ राहवे नमः। ॐ कुच्छनायकाय नमः। ॐ नवग्रहरक्षा कुरु कुरु नमः। ॐ मन्ये वरन् हरिहरादय एव दृष्ट्वा दृष्टेषु येषु हृदयस्वं त्वयं तोषिमेति विवीक्षते न भवता भुवि येन नान्य कस्मिन्मनो हरति नाथ भवान्तरेऽपि। ॐ नमो मणिभद्रे जय विजय पराजिते भद्रे लक्ष्यं कुरु कुरु स्वाहा। ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सर्वविघ्नं शान्तं कुरु कुरु स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीबटुकभैरवाय आपदुद्धारणाय महानश्यामस्वरूपाय दीर्घारिष्टविनाशाय नानाप्रकारभोगप्रदाय मम सर्वारिष्टं हन हन पच पच हर हर कच कच राजद्वारे जयं कुरु कुरु व्यवहारे लाभं वृद्धिं वृद्धिं रणे शत्रून् विनाशय विनाशय पूर्णा आयुः कुरु कुरु श्रीप्राप्तिं कुरु कुरु। ॐ फट् स्वाहा। ॐ नमो भगवते वासुदेवाय नमः। ॐ नमो भगवते विश्वमूर्तये नारायणाय श्रीपुरुषोत्तमाय रक्ष रक्ष युग्मदधिकं प्रत्यक्षं परोक्षं वा अजीर्णं पच पच विश्वमूर्तिकान् हन हन ऐकान्हिकं द्वाह्निकं त्राह्निकं चतुर्हण्णिकं ज्वरं नाशय नाशय चतुरग्निवातान् अष्टादशशयान् रागान् अष्टादशकुष्ठान् हन हन सर्वदोषं भञ्जय भञ्जय तत्सर्वं नाशय नाशय शोषय शोषय आकर्षय आकर्षय मम शत्रुं मारय मारय उच्चाटय उच्चाटय विद्वेषय विद्वेषय स्तम्भय स्तम्भय निवारय निवारय विघ्नं हन हन दह दह पच पच मथ मथ विध्वंसय विध्वंसय विद्रावय विद्रावय चक्रं गृहीत्वा शीघ्रमागच्छागच्छ चक्रेण हन हन पाविद्यां छेदय छेदय 84 चेटकान् विस्फोटान् नाशय नाशय वातशुष्कदृष्टिसर्पसिंहव्याघ्र द्विपद चतुष्पद अपरे बाह्यं ताराभिः भव्यन्तरिक्षम् अन्यान्यव्यापि केचिद् देशकालस्थानं सर्वान् हन हन विद्युन्मेघ नदी पर्वत अष्टव्याधि सर्वस्थानानि रात्रिदिनं चौरान् वशय वशय सर्वोपद्रवनाशनाय परसैन्यं विदारय विदारय परचक्रं निवारय निवारय दह दह रक्षां कुरु कुरु। ॐ नमो भगवते। ॐ नमो नारायणाय। ॐ फट् स्वाहा। ठः ठः। ॐ ह्रीं ह्रीं। ॐ ह्रीं क्लीं भुवनेश्वर्याः श्रीं ॐ भैरवाय नमः। हरि ॐ उच्छिष्टदेव्यै नमः। डाकिनी सुमुखी देव्यै महापिशाचिनी। ॐ ऐं ठ ठ। ॐ चक्रिण्या अहं रक्षां कुरु कुरु सर्वव्याधिहरणी देव्यै नमो नमः। सर्वप्रकारबाधाशमनमरिष्टं निवारणं कुरु कुरु फट्। श्रीं ॐ कुब्जिका देव्यै ह्रीं ठः स्वाहा। शीघ्रमरिष्टनिवारणं कुरु कुरु। शाम्बरी क्रीं ठः स्वाहा। शारिका भेदा महामाया पूर्णम् आयुः कुरु। हेमवती मूलं रक्षा कुरु। चामुण्डायै देव्यै शीघ्रं विघ्नं सर्वं वायुकफपित्तरक्षां कुरु। मन्त्र तन्त्र यन्त्र कवचग्रहपीडा नडतर पूर्वजन्मदोष नडतर यस्य जन्मदोष नडतर मातृदोष नडतर पितृदोष नडतर मारण मोहन उच्चाटन वशीकरण स्तंभन उन्मूलनं भूत प्रेत पिशाच जात जादू टोना शमनं कुरु। सन्ति सरस्वत्यै कण्ठिका देव्यै गलविस्फुटकायै विक्षिप्तशमनं महान् ज्वर क्षयं कुरु स्वाहा। सर्वसामग्रीभोगं सप्तदिवसं देहि देहि रक्षां कुरु। क्षणक्षण अरिष्टं निवारणं दिवसप्रतिदिवसदुःखहरणं मङ्गलकरणं कार्यसिद्धिं कुरु कुरु। हरि ओं श्रीरामचन्द्राय नमः। हरि ओं भूर्भुवः स्वः। चन्द्रतारा नवग्रह शेषनाग पृथ्वी देव्यै आकाशस्य सर्वारिष्टनिवारणं कुरु कुरु स्वाहा। ॐ ऐं ह्रीं श्रीं बटुकभैरवाय आपदुद्धारणाय सर्वविघ्ननिवारणाय मम रक्षां कुरु कुरु स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीवासुदेवाय नमः। बटुकभैरवाय आपदुद्धारणाय मम रक्षां कुरु कुरु स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीविष्णुभगवान् मम अपराधक्षमा कुरु कुरु। सर्वविघ्नं विनाशय मम कामना पूर्णं कुरु कुरु स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीबटुकभैरवाय आपदुद्धारणाय सर्वविघ्ननिवारणाय मम रक्षां कुरु कुरु स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं ॐ ॐ श्रीदुर्गादेवी रुद्राणि सहिता रुद्रदेवता कालभैरवसह बटुकभैरवाय हनुमानसह मकरध्वजाय आपदुद्धारणाय मम सर्वदोषशमाय कुरु कुरु। सकलविघ्नविनाशाय मम शुभमाङ्गलिककार्यसिद्धिं कुरु कुरु स्वाहा। एष विद्या महात्म्यं च पुरा मया प्रोक्तं ध्रुवं शमक्रतो तु हन्ते तान् सर्वाच्च बलिदानवाः। यपुमान् पठते नित्यम् एतत् स्तोत्रं नित्यात्मना तस्य सर्वान् हि सन्ति यत्र दृष्टिं गतं विषम् अन्यदृष्टिविषं चैव न देयं सङ्क्रमे ध्रुवम्। सङ्ग्रामे धारयेत्तम्बे उत्पाता च विसंशयः सौभाग्यं जायते तस्य परमं नात्र संशयः। द्रुतं सद्यं जयस्तस्य विघ्नस्तस्य न जायते किमत्र बहुनोक्तेन सर्वसौभाग्यसम्पदा। लभते नात्र सन्देहो नान्यथा वचनं भवेत् गृहीतो यदि वा यतं बालानां विविधैरपि। शीतं शमुष्णतां याति उष्णः शीतमयो भवेत् नान्यथा श्रुतये विद्या पठति कथितं मया। भोजपत्रे लिखितयन्त्रं गोरोचनमयेन च इमां विद्यां शिरो बद्ध्वा सर्वरक्षा करोतु मे। पुरुषस्य वाथवा नारी हस्ते बद्ध्वा विचक्षणः विद्रवन्ति प्रणशयन्ति धर्मस्तिष्ठति नित्यशयः। सर्वशत्रुरधो यान्ति शीघ्रं ते च पलायनम्। इति श्री भृगुऋषिकृतं सर्वारिष्टनिवारणं स्तोत्रं सम्पूर्णम्।